नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे भवतां समेषां हार्दिकं स्वागतम् अस्ति। विगते पाठे खद स्थैर्ये हिंसायां च इति धातोः रूपाणि लट् लकारम् आरभ्य आशीर्लिङ् लकार पर्यन्तम् उक्तानि। इदानीं लुङि लकारे रूपाणि वक्तव्यानि। तत्र लुङि लकारे वृद्धि विकल्पार्थं सूत्रम् उपस्थाप्यते। सूत्रमस्ति अतो हलादेर्लघोः। त्रिपदम् इदं सूत्रमस्ति। अतः षष्ठ्येकवचनान्तं हलादेः षष्ठ्येकवचनान्तं लघोः षष्ठ्येकवचनान्तम्। अत्र सूत्रे कानि कानि पदानि अनुवर्तनीयानि? सिचि वृद्धिः परस्मैपदेषु इति सूत्रं संपूर्णम् अनुवर्तते। नेटि इति सूत्रात् इति इति पदम् अनुवर्तते। न इति न अनुवर्तते। पूर्णोतेर्विभाषा इति सूत्रात् विभाषा इति पदम् अनुवर्तते। एवञ्च सूत्रस्यास्य अर्थः कः सम्पद्यते उच्यते वृत्तिकारेण। हलादेः लघोः अकारस्य इडादौ परस्मैपदपरे सिचि वृद्धिर्भास्यात्। इति इति यत् अनुवृत्तं नेटि इति सूत्रात् तत् सिचि इत्यस्य विशेषणं। तत्र तदन्त विधिं बाधित्वा सप्तम्यन्तत्वात् तदादि विधिर्भवति यस्मिन् विधिस्तदादा वल्ग्रहणे। अतः अर्थो भवति इडादौ सिचि। परस्मैपदेषु इति वर्तते। सिचि वृद्धिः परस्मैपदेषु। परस्मै पद परे परस्मैपदं परम यस्मात् तादृशे इडादौ सिचि परतः किं भवति? हलादेः लघोः अकारस्य वृद्धिर्वा भवति। हलादिर्यो धातुः सिचि परे धातु एव भवितुम् अर्हति। हलादिः कः धातुः? तस्य धातोः यः लघुः अकारः तस्य अकारस्य वृद्धिर्भवति। अकारस्य वृद्धिः आकारो भवति। सा च वृद्धिः विकल्पेन भवति। पक्षे भवति पक्षे न भवति। अतः वृद्धि विकल्पेन रूपद्वयं जायते। यथा हलादिः धातुः अस्ति। प्रकृतः खद इति धातुः। तस्य लघुः अकारः अस्ति। दकारात् पूर्वः हकारोत् हकारात् उत्तरः अकारः सः लघुः अस्ति। यदि संयोगः परः भवति तदा गुरुः भवति। अत्र तु संयोगः परः नास्ति। अतः अकारः लघुः अस्ति। ह्रस्वं लघु इति सूत्रात्। हलादेः खद धातोः लघोः अकारस्य इडादौ परस्मैपद परे सिचि परतः वृद्धिः विकल्पेन भवति। खद धातुः शेट वर्तते। अतः लुङि लकारे यः वलादिः आर्धधातुकः सिच वर्तते तस्य वलाद्यार्धधातुकत्वात् इडागमो भवति।
तस्मिन् परतः किंच अयं धातुः परस्मैपदी वर्तते। अतः सिचः परः परस्मैपद संज्ञकः प्रत्ययः अस्ति तिवादिः। परस्मैपद पर के अर्थात तिवादी पर के इडादौ शिचि परे धातोः हलादेः खद इत्यस्य लघोः अकारस्य वृद्धिः विकल्पेन भवति। एवं वृद्धि पक्षे अखादीत इति रूपं भवति, वृद्ध्यभावे अखदीत इत्यपि रूपं भवति। खद धातुर लुङि लकारे अडागमे लुङ स्थाने प्रथम पुरुष एकवचने तिवादेशे अखदति ते इकार लोपे इतश्च इति सूत्रेण शपं बाधित्वा चलि लुङि इति चलौ चलेः स्थाने चलेः सिच इति सिजादेशे सिचः बलाद्यार्थ धातुकत्वात् इडागमे तकारस्य अप्रिक्तस्य अस्ति सिचो प्रिक्ते इति ईडागमे अखद इ स इ त इति रूपम् अस्ति। एतादृश्याम् अवस्थायां वद ब्रज हलन्तस्याचः इति सूत्रेण हलन्त लक्षणा वृद्धिः नित्यं प्राप्ता। तस्याः वृद्धिर् निषेधो भवति नेति इति सूत्रेण। इदादौ सिचि परे हलन्त लक्षणा वृद्धिर् न भवति। अतः नेति इति निषेधानन्तरम् अनेन अतो हलादिर्लघुः इति सूत्रेण इडादौ परस्मैपद परके सिचि परतः खद इति हलादेर् धातोः अकारस्य विकल्पेन वृद्धिः जाता। अकारस्य वृद्धिः आकारो जातः। तदा रूपं जातम् अखाद इ स इ त इट इति इति सकार लोपे इकारस्य ईकारस्य च द्वयोः स्थाने दीर्घे एकादेशे वर्ण सम्मेलने रूपं भवति अखादीत। अखादीत अखादिष्टाम अखादिषुः अखादीः अखादिष्टम अखादिष्ट अखादिशम अखादिष्व अखादिष्म वृद्ध्य भावे रूपाणि भवन्ति अखादीत अखादिष्टाम अखादिषुः अखादीः अखादिष्टम अखादिष्ट अखादिशम अखादिष्व अखादिष्म। दृङि लकारे कश्चित् विशेषो नास्ति। दृङि लकारे अडागमे तिवादेशे ते इकारस्य लोपे शपं बाधित्वा स्यतासील हृदतो इति स्य प्रत्यये बलाद्यार्थ धातुकत्वात् तस्य इडागमे इटः इकारात् परस्य स्यस्य सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशे वर्ण सम्मेलने रूपं भवति अखादिष्यत् इति। एवं अखादिष्यत् अखादिष्यताम् अखादिष्यन् अखादिष्यः अखादिष्यतम् अखादिष्यत अखादिष्यम् अखादिष्याव अखादिष्यामः इति खद धातोः रूपाणि जातानि। अग्रे कः धातुः वर्तते बद स्थैर्ये। स्थैर्ये स्थिरी भावे स्त्री भवन क्रियायां खद धातोः अपि स्थैर्यम् अर्थः अस्यापि स्थैर्यम् अर्थः अस्ति। पवर्गीय आदिः यस्य धातोः आदिः बकारः वर्तते। पवर्गीय प प ब भ म बकारः न तु वकारः। दन्त्योष्ठः वकारः अस्य धातोः आदिः वर्णो नास्ति। यदि वकारः आदिः स्यात् तदा लिटि न शश दद वादिगुणानाम् इत्यनेन हेत्वाभ्यास लोपयोः निषेधः स्यात्। बकारादिः अस्ति अतः हेत्वाभ्यास लोप निषेधो न भवति किन्तु हेत्वाभ्यास लोपौ भवतः। अस्य धातोः रूपाणि लटि बदति बदतः बदन्ति बदसि बदथः बदथ बदामि बदावः बदामः। लिटि बबाद वेदतुः वेदुः वेदिथ वेदतुः वेद बबाद बबद वेदिव वेदिम। लुटि बदिता बदितारौ बदितारः बदितासि बदितास्थः बदितास्थ बदितास्मि बदितास्वः बदितास्मः। लिटि बदिष्यति बदिष्यतः बदिष्यन्ति बदिष्यसि बदिष्यथः बदिष्यतः
बदिष्यामि बदिष्यावः बदिष्यामः। लोटी बदतु बदतात बदताम बदन्तु बद बदतात बदतम बदत बदानि बदाव बदाम। लङि अबदत अबदताम अबदन अबदः अबदतम अबदत अबदम अबदाव अबदाम। विधिलिंगी बदेत बदेताम बदेयुः बदेह बदेतम बदेत बदेयम बदेव बदेम। आशीर्लिंगी बद्यात बद्यास्ताम बद्यासु बद्याह बद्यास्तम बद्यास्त बद्यासम बद्यास्व बद्यास्म। खद धातुवत् लुङि अस्यापि रूपद्वयम्। बद अयमपि हलादिः धातुः वर्तते। अस्य लघुः अकारः अस्ति। अयं धातुः शेट अस्ति। अतः परस्मैपद पर के इडादौ सिचि परतः अकारस्य वृद्धि विकल्पेन भवति। वृद्धि पक्षे अबादीत अबादिष्टाम अबादिषुः अबादीः अबादिष्टम अबादिष्ट अबादिशम अबादिष्व अबादिष्म। वृद्ध्य भावे अबदीत अबदिष्टाम अबदिषुः अबदीः अबदिष्टम अबदिष्ट अबदिशम अबदिष्व अबदिष्म। लृङि अबदिष्यत अबदिष्यताम अबदिष्यन् अबदिष्यः अबदिष्यतम अबदिष्यत अबदिष्यम अबदिष्याव अबदिष्याम। इति रूपाणि ज्ञातानि। लिखितम् अस्ति लिटि वेदतुः वेदित यत्वाभ्यास लोपम दर्शयति। बबाद बबद नलुत्तमो वा इत्यनेन उत्तम पुरुष नलः विकल्पेन अनित्वात् अनित्व पक्षे वृद्धि अनित्वाभाव पक्षे वृद्ध्यभावः। अबादित अवधित अतु हलादिर लगो इत्यनेन वृद्धि विकल्पः। अग्रे धातुः वर्तते गद व्यक्तायां वाचि। स्पष्टवाणी मनुष्याणां भवति। मनुष्याणां वाण्याम् अर्थे अयं धातुः वर्तते। गद धातु मनुष्याणां या स्पष्टा वाक् यत्र वर्णाः स्पष्टाः भवन्ति ध्वनिः स्पष्टः भवति शब्दाः स्पष्टाः भवन्ति वाक्यानि स्पष्टानि भवन्ति तादृश्यां वाचि अयं धातुः प्रयुज्यते। गद धातोः लटि टिपि शपि रूपाणि भवन्ति। गदति गदतः गदन्ति गदसि गदथः गदथ गदामि गदावः गदामः। पूर्वम् अस्य धातोः सर्वाणि रूपाणि वक्तव्यानि। अनन्तरम् अणत्व विध्यर्थं यत् सूत्रं तद् व्याख्यास्यते। लिटि गद धातोः लिटि टिपि टिपः नलादेशे धातोर् द्वित्वे पूर्वस्य अभ्यास संज्ञायां हलादिशेषे गकारस्य कुहोश्चुः इति चुत्वे जकारे जकारस्य जस्त्वे जकारे जगद अणल् अणित वर्तते तस्मिन् परतः उपधायाः अकारस्य वृद्धिः। अतः उपधायाः इत्यनेन अकारस्य वृद्धिः आकारः। तर्हि प्रथम पुरुषैकवचने रूपं भवति जगाद। द्विवचनादिषु अणित्वाभावात् वृद्धिर् न भवति। उत्तम पुरुषैकवचने नलुत्तमो वा इति विकल्पेन अणित्वात् अणित्वपक्षे वृद्धिः अणित्वाभावे वृद्ध्यभावः एवं रूपद्वयं भवति। तर्हि लिटि रूपाणि भवन्ति जगाद जगदतुः जगदुः जगदिथ जगदतुः जगद जगाद जगद जगदिव जगदिम। अत्र धातौ अतः एक हल मध्ये नादेशादेर लिटि खलि च सेटि आभ्याम सूत्राभ्याम एत्वाभ्यास लोपौ न भवतः। कुतः यतो हि अत्र वैरूप्य संपादकः लीननिमित्तकः आदेशो भवति। कुहोश्चुः इति जकारस्य चुत्वं जकारः तेन रूपे वैरूप्यं विभिन्न रूपता आयाति। अतः अत्र हेत्वाभ्यास लोपौ न भवतः।
लुटी गदिता गदितारौ गदितारः गदितासि गदितास्थः गदितास्थ गदितास्मि गदितास्वः गदितास्मः लृटी गदिष्यति गदिष्यतः गदिष्यन्ति गदिष्यसि गदिष्यथः गदिष्यत गदिष्यामि गदिष्यावः गदिष्यामः लोटी गदतु गदतात गदतां गदन्तु गद गदतात गदतं गदत गदानि गदाव गदाम लङि अगदत अगदताम अगदन अगदः अगदतम अगदत अगदम अगदाव अगदान विधिलिंगी गदेत गदेताम गदेयुः गदेः गदेतम गदेत गदेयम गदेव गदेम आशीर्लिंगी गद्यात् गद्यास्ताम गद्यासु गद्याः गद्यास्तम गद्यास्त गद्यासम गद्यास्व गद्यास्म लुङि तथैव रूपद्वयं वृद्धि पक्षे अगादीत अगादिष्टाम अगादिषुः अगादीः अगादिष्टम अगादिष्ट अगादिशम अगादिष्व अगादिष्म वृद्ध्य भावे अगदीत अगदिष्टाम अगादिषुः अगादीः अगादिष्टम अगादिष्ट अगादिशम अगादिष्व अगादिष्म लृङि अगदिष्यात् अगदिष्यताम अगदिष्यन् अगदिष्यः अगदिष्यतम् अगदिष्यत अगदिष्यम् अगदिष्याव अगदिष्यामः रूपाणि सर्वाणि युक्तानि इदानीम् अणत्व विद्यार्थं सूत्रमस्ति उदाहरणम् अस्ति तस्य प्रणि गदति गदति इत्यत्र तिङन्तरूपात् प्राक् धातोः प्राक् प्र नि अनयोः उपसर्गयोः योगे सति प्रनि गदति अत्र प्र इत्यत्र अणत्वनिमित्तं वर्तते रेफः तस्मात् परः वर्तते अकारः अट् तद्व्यवधाने अट् कुपवाङ् व्यवायेपि इत्यनेन अणत्वं भवितुं नार्हति कुतः असमानपदत्वात् तत् अणत्वं भवति समानपदे रसाभ्यां नोणः समानपदे अट्कुपाङ् व्यवायेपि यत्र एकपदस्थं निमित्तं तत्पदस्थः एव स्थानी भवति तत्र तत्रणत्वं प्रवर्तते अत्र तु भिन्नपदत्वं वर्तते प्र इति पदं भिन्नं नि इति पदं भिन्नं गदति इति पदं भिन्नं गदति इति तिङन्तं प्र नि एतौ सुबन्तौ अतः अप्राप्त अणत्व विधानार्थम् इदं सूत्रम् उपस्थाप्यते किमस्ति सूत्रं नेर् गद नद पत पद घू मा स्यति हन्ति याति वाति द्राति साति वपति वहति शाम्यति चिनोति वेग्धिषु च सूत्रे अत्र कियन्ति पदानि सन्ति द्वे एव पदे स्तः एकं नेः षष्ठ्येकवचनान्तम् अपरं गद इत्यारभ्य वेग्धिषु इति पर्यन्तं सप्तमी बहुवचनान्तम् वेग्धिषु च अन्ते च इति अव्ययमस्ति अन्ते च इति अव्ययमस्ति द्वितीयं यत् पदं तत्र गदादीनां कति सन्ति गदादयः गदादयः कति सन्ति परिगणिताः सप्तदश सन्ति तेषां सर्वेषां द्वन्द्वः वर्तते गदश्च नदश्च पतश्च पदश्च घुश्च माश्च स्यतिश्च हन्तिश्च यातिश्च वातिश्च द्रातिश्च सातिश्च वपतिश्च वहतिश्च शाम्यतिश्च
चिनोतिश्च देग्धिश्च इति गदनादादि देग्धाया तेषु गदनादादि ते देग्धिषु च इति अव्ययम्। किं भवति अनेन सूत्रेण? नेर् नस्य णत्वं भवति। रसाभ्यां नोणः समानपदे इति सूत्रे समानपदे इति पदं विहाय अन्यानि पदानि यानि सन्ति तानि अनुवर्त्यन्ते। रसाभ्यां नः णः किंच अट्कुब्वाङ् व्यवायेपि इत्यपि अनुवर्तनीयम्। किंच उपसर्गादसमासेपि णोपदेशस्य इति सूत्रात् उपसर्गात् इति पदम् अनुवर्तनीयम्। तच्च उपसर्गपदम् उपसर्गस्थे लाक्षणिकम् यथा उपसर्गात् शृणोति इत्यत्र तथैव अत्रापि। तेन अर्थः कः भवति? सूत्रस्यास्य उपसर्गस्थात् निमित्तात् परस्य नेर् नस्य णः स्यात्। कदा स्यात्? गदादिषु परेषु सत्सु। पूर्वं तादृशः उपसर्गः स्यात् यत्र णत्वस्य निमित्तं भवेत्। णत्वस्य निमित्ते स्तः रेफः षकारश्च। उपसर्गेषु षकारस्तु नास्ति, रेफः अस्ति। प्र इत्यत्र, परा इत्यत्र, परि इत्यत्र च। प्रति इत्यत्रापि रेफः अस्ति, किन्तु तत्र तकारः रेफात् परः वर्तते, तद् व्यवधाने तु णत्वं न भवति। अट्कुप्वाङ् नुम् व्यवाये भवति। तकारः अट्कुप्वाङ् नुम् भिन्नः वर्तते। अडात् अडादि भिन्न व्यवधाने णत्वं न भवति। व्यवधाने यदि भवति तर्हि अडादीनामेव व्यवधाने भवति। तद् व्यवधानम् एकेन वर्णेन वा स्यात् अनेकैर्वर्णैर् वा स्यात्। अट्कुब्बाङ् नुम् व्यवायेपि इति सूत्रे वृत्तौ लिखितम् अस्ति। एतैर्वर्णैर् व्यस्तैर् यथा संभवं मिलितैश्च व्यवधानेपि णत्वं भवति। प्र इत्यत्र रेफात् परः अकारस्य व्यवधानं वर्तते। परा इत्यत्रापि रेफात् परः आकारस्य व्यवधानं वर्तते। परि इत्यत्र रेफात् परः इकारः व्यवधानं वर्तते। प्रति इत्यत्र रेफात् परः तकारः अपि व्यवधानं वर्तते। इकारस्तु वर्तते एव, इकारः अड् अस्ति, परन्तु तकारः अडादि भिन्नः अस्ति। अतः तद् व्यवधाने णत्वं न भवति। चु टु तु ल शर्व्यवाये न, चवर्गव्यवाये टवर्गव्यवाये तवर्गव्यवाये लकारव्यवाये शर्व्यवाये णत्वं न भवति। केषां व्यवाये भवति? अडादीनामेव व्यवाये। अट कवर्ग पवर्ग आङ् नुम् एतेषाम् एव व्यवाये भवति। अतः प्र परा परि एतेभ्यः णत्व निमित्त घटितेभ्यः उपसर्गेभ्यः परः यः निः उपसर्गः तस्य अवयवः यः नकारः तस्य नकारस्य णत्वं भवति। कदा भवति? यदा गदादयः धातवः परे स्युः तदा भवति। अत्र गद धातुः वर्तते। सूत्रे प्रथमः एव धातुः अस्ति गद, स एव धातुः अत्र वर्तते। गदति इत्यस्मिन् पदे परतः प्र इति उपसर्गस्थात् रेफ रूप निमित्त घटितात् परस्य नेः नकारस्य णत्वम् अनेन सूत्रेण विधीयते। प्र नि गदति। प्र इत्यत्र उपसर्गस्थः रेफः निमित्तं वर्तते, तस्मात्
अकार व्यवहितः नि इति उपसर्गस्य नकारः वर्तते, तस्य नकारस्य स्थाने अनेन सूत्रेण गद धातौ परे णत्वं भवति। णत्वे कृते किं रूपं भवति? प्रणिगदति। एवमेव अन्येषाम् अपि धातूनां रूपाणि ऊहनीयानि। णद धातौ परे अग्रे आगच्छति णद अव्यक्ते शब्दे णोपदेशः अस्ति। णोनः इत्यनेन णकारस्य नकारादेशो भवति। नद इति धातुः भवति, नदति इति रूपं भवति। तत्रापि प्र-नि इति उपसर्गयोगे नद धातौ परतः नेह नकारस्य णत्वं भवति। प्रणिनदति, णि प्रणिनदति इति रूपं जायते। गद नद पत, पद पत धातुः वर्तते, पत्लि गतौ लृदित वर्तते। लृदित्वात् लुङि श्लेह अंगादेशो भवति। अपप तत् इति रूपं जायते। पतः पुम् इति पुमागमेन। पत धातोः लुङि श्लेह स्थाने अंगादेशे कृते पतः पुम् इति सूत्रेण धातोः पुमागमे सति किं रूपं जायते? अपप तत्। तस्मिन् पत धातौ परतः नेह नकारस्य णत्वं भवति। किं रूपं भवति? प्रणिपतते। प्रसिद्धः शब्दः अस्ति प्रणिपातः। तत्रापि प्र इति उपसर्गात् परस्य नेह नकारस्य णत्वं पत धातौ परतः। पातः इति पत धातोः कृदन्तं रूपं प्रणिपातः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। प्रणिपातः प्रणिपतनं प्रणतिः साष्टांगं प्रणतिः भवति प्रणिपातः। पत धातौ परतः भवति नेरणत्वं। पत धातोः अग्रे वर्तते पद धातुः। पद गतौ अयमपि गत्यर्थकः। दिवादौ वर्तते, आत्मनेपदी वर्तते। पद्यते इति रूपं लटि भवति। तत्रापि प्र-नि इति उपसर्गयोगे प्रणिपद्यते इति रूपं जायते। नेह नकारस्य णत्वं भवति। पदः परं वर्तते भू। भू इत्यत्र विचारणा कार्या। क्या विचारणा? भूसंज्ञा अस्ति। धा धा ग्वदाप् इति सूत्रेण दारूपस्य धारूपस्य च धातोः भूसंज्ञा भवति। अदाप दाप दैपौ विना। दाप धातोः न भवति, दैप धातोश्च न भवति। दैप अपि दाप शब्देन गृह्यते। पकारे अनुबंधे सत्यपि एजन्तत्वं न विहन्यते। नानुबन्धकृतमनेजन्तत्वम् इति परिभाषया तेन दैप इत्यस्य एजन्तत्वात् आदि च उपदेशेषिति इति आत्वे दाप शब्देन गृह्यते। एकस्तु दाप धातुः उपदेशे वर्तते। दाप लवने अदादौ दाति इति रूपं भवति। अपरः दैप धातुः वर्तते। दैप शोधने भ्वादौ तस्य दायति इति रूपं भवति। अत्र दाधा ग्वदाप् इति सूत्रे अदाप इत्यत्र दाप शब्देन उभयोर्ग्रहणं वर्तते। दापश्च दैपश्च। दाप प्रतिपदोक्तः, दैप लाक्षणिकः। अत्र लक्षण प्रतिपदोक्त परिभाषा न प्रवर्तते। यतोहि तां परिभाषां बाधित्वा परिभाषा प्रवर्तते गा मा दा ग्रहणेष्वविशेषः। गा मा दा ग्रहणेष्वविशेषः। अविशेषतया समानरूपतया प्रतिपदोक्तस्यापि लाक्षणिकस्यापि ग्रहणं भवति। गा ग्रहणे दा ग्रहणे मा ग्रहणे। अत्र दा ग्रहणम् अस्ति। दाधा ग्वदाप् दा शब्देन
दापदैपोः अदाप इत्यत्र दापदैपोः उभयोर्ग्रहणं भवति अतएव वृत्तौ लिखितं वर्तते दापदैपौ विना। दापं विहाय दैपं च विहाय दारूपस्य धातोः भूसंज्ञा भवति। कः अस्ति दारूपो धातुः? दारूपाः ये धातवः सन्ति ते विचारणीयाः। दुदाय दाने अयं धातुः वर्तते जुहोत्यादिगणे। रूपं भवति ददाति दत्ते नित्वात् उभयपदी वर्तते। दारूपः अयं धातुः अस्ति एकः। अपरः दान दाने अयं भ्वादौ वर्तते। अस्यैव दानः स्थाने यच्छ आदेशो भवति शिति प्रत्यये शबादौ परतः। सूत्रं स्मर्यते केन सूत्रेण दानः पा ग्राद मा स्था म्ना दान दृश्यर्ति सर्ति शद सदाम पिब जिग्र धम तिष्ठ मन यच्छ पश्यर्छ धौ श्रीय सीधा। दानः स्थाने यच्छादेशो भवति यच्छति इति रूपं भवति। एतौ द्वौ दारूपौ किंच यथोक्तं पूर्वं दापदैपोः प्रसंगे यत् अत्र लक्षण प्रतिपदोक्त परिभाषा न प्रवर्तते यथा प्रतिपदोक्तस्य तथैव लाक्षणिकस्यापि ग्रहणं भवति। अतः दुदाय दाने दान दाने एतौ तु प्रतिपदोक्तौ धातु वर्तेते दारूपौ अन्यौ द्वौ लाक्षणिकौ अपि वर्तेते तौ कौ दो अवखण्डने दिवादौ द्यति इति रूपं तस्य भवति। तस्यापि आदेच उपदेशे शिति इत्यनेन इत संज्ञक शकारादि प्रत्यय विषयान् विहाय अन्यत्र किं भवति एचः आत्वं भवति। दो इत्यत्र एच वर्तते ओकारः तस्य ओकारस्य आत्वं भवति दा इति रूपं जायते। अस्य लाक्षणिकस्यापि ग्रहणं कर्तव्यम् अस्यापि भूसंज्ञा भवति। एवं देङ् रक्षणे अयं द्वादौ वर्तते आत्मनेपदी दयते इति रूपं भवति। अस्यापि एचः एकारस्य आत्वे कृते दा इति रूपं जायते अशिति विषये। अतः अस्यापि ग्रहणम्। एवं च दारूपाः धातवः चत्वारः संजाताः एतेषां चतुर्णाम् अपि भूसंज्ञा अस्ति। के सन्ति चत्वारः? दुदाय दाने जुहोत्यादिगण पठितः दान दाने भुआदिगण पठितः दो अवखण्डने दिवादिगण पठितः किंच देङ् रक्षणे भुआदिगण पठितः। एतेषां चतुर्णां भूसंज्ञा वर्तते। एवं च धारूपाः धातवः ते के सन्ति? धारूपौ धातु द्वावेव वर्तेते। एकः प्रतिपदोक्तः दुधाय धारण पोषणयोः जुहोत्यादिगण पठितः यस्य दधाति धत्ते इति रूपं भवति। अपरश्च धेट् पाने भुआदिगण पठितः यस्य धयति इति रूपं भवति। एतेषां षण्णां दारूपाणां धारूपाणां च धातूनां भूसंज्ञा वर्तते। अतः एतेषु सर्वेषु धातुषु परतः नेरणकारस्य णत्वं भवति। उपसर्गस्थात् निमित्तात् यदि परः अस्ति तर्हि। उदाहरणं प्रणिददाति प्रणियच्छति प्रणिद्यति प्रणिदयते दारूपाणां। प्रणिदधाति प्रणिधयति धारूपयोः। षण्णानाम् उदाहरणानि जातानि। अत्र ये केचन प्रश्नाः स्युः तेषां समाधानम् अग्रिमेषु पाठेषु करिष्यते। अत्र तु व्याख्या अपेक्ष्यते सूत्रे
सर्वेषाम् उदाहरणानि दातव्यानि किञ्च माङ् विषयेपि अधिका व्याख्या अपेक्ष्यते मा धातु विषये तत् सर्वम् अग्रिमे पाठे व्याख्यास्यते। अद्य अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।